श्रीनृसिंहमृत्युञ्जय स्तोत्रम्। मार्कण्डेय उवाच नारायणं सहस्राक्षं पद्मनाभं पुराधनं प्रणतोऽस्मि हृषीकेशं किं मे मृत्युः करिष्यति। गोविन्दं पुण्डरीकाक्षम् अनन्तमजमव्ययं केशवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वासुदेवं जगद्योनिं भानुवर्णमतीन्द्रियं दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। शङ्खचक्रधरं देवं चन्नरूपिणमव्ययम् अधोक्षजं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वाराहं वामनं विष्णुं नरसिंहं जनार्दनं माधवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। पुरुषं पुष्करं पुण्यं क्षेमबीजं जगत्पतिं लोकनाथं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। भूतात्मानं महात्मानं जगद्योनिमयोनिजं विश्वरूपं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। सहस्रशीर्षं देवं व्यक्त्याव्यक्तं सनातनं मगायोगं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। इत्युदीरितमाकर्ण्य स्तोत्रं तस्य महात्मनः अभयादस्ततो मृत्युर्विष्णुदूतैश्च पीडितः। इति तेन जो मृत्युर्मार्कण्डेयेन धीमिता प्रसन्ने पुण्डरीकाक्षे नृसिंहे नास्ति दुर्लभम्। मृत्युञ्जयमिदं पुण्यं मृत्युप्रशमनं शुभं मार्कण्डेयहितार्थाय स्वयं विष्णुरुवाच यः। इदं पठते भक्त्या त्रिकालं नेतशुचिः नाकाले तस्य मृत्युः स्यान्नरस्याच्युते तथः। हृत्पद्ममध्ये पुरुषं पुराणं नारायणं शाश्वतमाधिदेवं संचिन्त्य सूर्यादपि राजमानं मृत्युं स योगी जितवांस्तथैव। इति श्रीनृसिंहमृत्युञ्जयस्तोत्रं सम्पूर्णम्।